सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम्
अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अतपापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने
वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथिनाथं श्रीविश्वनाथं शरणं प्रपद्ये।
सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। सानन्दिमानन्दिवने वसन्तम् आनन्दिकन्दम् अत्पापवृन्दं वाराणसीनाथं नाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये।